अथ तृतीयोऽध्यायः। भगवान के अवतारों का वर्णन। सूत उवाच जगृहे पौरुषम रूपम् भगवान् महदादिभिः सम्भूतम् षोडशकलम् आदौ लोकसृक्षया यस्यां वसिषयानस्य योगनिन्द्राम्बितन्वतः नाभिहृदाम्बुजादासीत् ब्रह्मा विश्वसृजाम् पतिः यस्यावयवसंस्थानै कल्पितो लोकविस्तरः तद्वै भगवतो रूपम् विशुद्धम् सत्त्वमूर्जितम् पश्यन्त्यदो रूपमदभ्रचक्षुषा सहस्रपादोर्भुजाननाद्भुतम् सहस्रमूर्धश्रवणाक्षिनासिकम् सहस्रमौल्यम् वरकुण्डलोल्लसत् एतन्नावताराणाम् निधानम् बेजमव्ययम् यस्यांशांसे न सृज्यन्ते देवतिर्यङ्नरादयः स एव प्रथमम् देवः कौमारम् सर्गमास्थितः चचार दुश्चरम् ब्रह्मा ब्रह्मचर्यमखण्डितम् द्वितीयम् तु भवायास्य रसातलगताम् महीम् उद्धरिष्यन्नुपादत्त यज्ञेश सौकरम् वपुः तृतीयम् ऋषिसर्गम् च देवर्षित्वमुपेत्य सः तन्त्रम् सात्वत्तमाचष्ट निष्कर्म्यम् कर्मणाम् यतः तुर्ये धर्मकलासर्गे नरनारायणावृषे भूत्वात्मोपशमोपेत अकरो दुश्चरम् तपः पञ्चमः कपिलो नाम सिद्धेशः कालविप्लुतम् प्रोवाचासुरये साङ्ख्यम् तत्त्वग्रामविनिर्णयम् षष्ठे अत्रेरपत्यत्वम् वृतः प्राप्तो न सूयया आन्वेक्षिके मलक्कार्य प्रह्लादादिव्य ऊचिवान् ततः सप्तम आकूत्याम् रुचिर्यज्ञोऽभ्यजायत स यामाद्ये सुरगणै रपात्स्वायम्भुवान्तरम् अष्टमे मेरुदेव्याम् तु नाभिर्जात उरुक्रमः दर्शयन् वर्त्मधीराणाम् सर्वाश्रम नमस्कृतम् ऋषिभिर्याचितो भेजे नवमम् पार्थिवम् वपुः दुग्धे मामोषधिर्विप्रा तेनायम् स उषत्तमः रूपम् स जगृहे मात्स्यम् चाक्षुषो दधि सम्प्लवे नाभ्यारोप्य महीमय्याम् अपाद्वैवस्वतम् मनुम् सुरासुराणाम् मुदधिम् मत्नता मन्दराचलम् दध्ने कमठरूपेण पृष्ठ एकादशे विभुः धान्वन्तरम् द्वादशमम् त्रयोदशममेव च अपाययत्सुरानन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशम् नारसिंहम् बिभ्रद्दैत्येन्द्रमूर्जितम् ददार कर्जर्वक्षस्य एरकाम् कटकृद्यथा पञ्चदशम् वामनकम् कृत्वा गादध्वरम् बलेः पदत्रयमयाचमानः प्रत्यादित्सुस्त्रिविष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्तकृतवः कुपितो निक्षत्रामकरोन्महीम् ततः सप्तदशे जातः सत्यवत्याम् पराशरात् चक्रे वेदतरो शाखा दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहादीने चक्रे वीर्याण्यतः परम् एकोनविंशे विंशतिमे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविते भुवौ भगवान् हरद्भरम् ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषाम् बुद्धो नाम्ना जनसुतः कीकटेषु भविष्यते अथासो युगसन्ध्यायाम् दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्किर्जगत्पतेः अवताराय सङ्ख्येया हरे सत्त्वनिधिर्द्विजाः यथा विदासिनः कुल्याः सरसस्यु सहस्रशः ऋषयो मनवो देवा मनुपुत्रा महोजसः कलाः सर्वे हरेरैव सप्रजापतयस्तथा एते चांशकला पुंसः कृष्णस्तु भगवान् स्वयम् इन्द्रारिव्याकुलम् लोकम् नृडयन्ति युगे युगे जन्म गुह्यम् भगवतो य एतत्प्रयतो नरः सायम् प्रातर्गृणन् भक्त्या दुःखग्रामाद् विमुच्यते
एतद्रूपम् भगवतो यरूपस्य चिदात्मनः मायागुणैर्विरचितम् महदादिभिरात्मने यथा नभसि मेघौघो रेणुर्वापार्थिवो निले एवम् द्रष्टरदृश्यत्वम् आरोपितमबुद्धिभिः अतः परम् यदव्यक्तम् अव्यूढगुणव्योहितम् अदृष्टाश्रुतवस्तुत्वात् सजीवो यत्पुनर्भवः यत्रे मे सदसद्रूपे प्रतिषिद्धे स्वसंविदा अविद्ययात्मनि कृते इति तद्ब्रह्मदर्शनम् यद्येषोपरता देवे माया वैशारदे मतिः सम्पन्न एवेति विदुः महिम्नि स्वे महीयते एवम् जन्मानि कर्माणि यकर्तुरजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पतेः स वा इदम् विश्वममोघलीलः सृजत्यवत्यति न सज्जतिस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षड्वर्गिकम् जिघ्रति षड्गुणेशः न चास्य कश्चिन्निपुणेन धातुः अवेति जन्तुः कुमनेश ऊतिः नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटचर्यामिवाग्यः स वेद धातुः पदविम् परस्य दुरन्तवीर्यस्य रथाङ्गपाणेः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम् अतेह धन्या भगवन्त इत्थम् यद्वासुदेवेऽखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावम् न यत्र भूयः परिवर्त उग्रः इदम् भागवतम् नाम पुराणम् ब्रह्मसंहितम् उत्तमश्लोकचरितम् चकार भगवान् ऋषिः निःश्रेयसाय लोकस्य धन्यम् स्वस्तयन्महत् तदिहम् ग्राहयामास सुतमात्मवताम् वरम् सर्ववेदेतिहासानाम् सारम् सारम् समुद्धृतम् स तु संस्रावयामास महाराजम् परीक्षितम् प्रायोपविष्टम् गङ्गायाम् परेतम् परमर्षिभिः कृष्णे स्वधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशामेष पुराणार्कोऽधुनोदितः तत्र कीर्तयतो विप्रेर्षेर्भूरि तेजसः अहम् चाद्यगमम् तत्र निविष्ट तदनुग्रहात् सोऽहम् वस्रावयिष्यामि यथाधीतम् यथा मते इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषीयोपाख्याने तृतीयोऽध्यायः। अथ अष्टमोऽध्यायः। गर्भ में परीक्षित की रक्षा, कुंती के द्वारा भगवान की स्तुति और युधिष्ठिर का शोक। सूत उवाच अथ ते सम्परेतानाम् स्वानामुदकमिच्छताम् दातुम् स कृष्णा गङ्गायाम् पुरस्कृत्य ययोस्त्रियः ते नियोदकम् सर्वे विलप्य च भृशम् पुनः आप्लुता हरिपादाब्ज रजपूतसरिज्जले तत्रासेनम् कुरुपतिम् धार्तराष्ट्रम् सहानुजम् गान्धारीम् पुत्रशोकार्ताम् प्रथाम् कृष्णाम् च माधवः सत्वयामास मुनिभिः हतबन्धुञ्छुचार्पितान् भूतेषु कालस्य गतिम् दर्शयन्न प्रतिक्रियाम् साधयित्वा जतः शत्रो स्वम् राज्यम् कितविर्हृतम् घातयित्वा सतो राज्ञः गचस्पर्शक्षतायुषः याजयित्वा श्वमेधैस्तम् त्रिभिरुत्तमकल्पकैः तद्यशः पावनम् दिक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च सेनयोद्धव संयुतः द्वैपायनादिभिः विप्रैः पूजितैः प्रतिपूजितः गन्तुम् कृतमतिर्ब्रह्मन् द्वारकाम् रथमास्थितः उपलेभे विधावन्तीम् उत्तरम् भयविह्वलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यम् त्वदभयम् पश्ये यत्र मृत्यो परस्परम् अविद्रवति मामेष शरस्तप्तायसो विभो कामम् दहतु माम् नाथ मामे गर्भो निपात्यताम् सूत उवाच
उपधार्य वचस्तस्य भगवान् भक्तवत्सलः अपाण्डवमिदम् कर्तुम् द्रोणैरस्त्रमबुध्यत तय्येवाथ मुने श्रेष्ठ पाण्डवा पञ्चसायकान् आत्मनो विमुखान् देप्तान् लक्ष्यास्त्राण्युपपादतुः व्यसनम् वीक्ष्य तत्तेषाम् अन्यविषयात्मनाम् सुदर्शनेन स्वास्त्रेण स्वानाम् रक्षाम् व्यधाद्विदुः अन्तस्थ सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भम् वैराट्या कुरुतन्तवे यद्यप्यस्त्रम् ब्रह्मशिर त्वमोघम् च प्रतिक्रियम् वैष्णवम् तेज आसाद्य समशाम्यत् भृगुद्वः मामस्ताह्येतदाश्चर्यम् सर्वाश्चर्यमयेच्युते य इदम् मायया देव्या सृजत्यवति हन्त्यजः ब्रह्म तेजो विनिर्मुक्ते रात्मजे सह कृष्णया प्रयाणाभिमुखम् कृष्णम् इदमाह प्रथासते कुन्त्य उवाच नमस्ये पुरुषम् त्वाद्यम् ईश्वरम् प्रकृते परम् अलक्ष्यम् सर्वभूतानाम् अन्तर्बहिरवस्थितम् माया जवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहंसानाम् मुनीनाम् ममलात्मनाम् भक्तियोगविधानार्थम् कथम् पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यथा ऋषिकेशखलेन देवकी कंसेन रुद्धाति चिरम् शुचार्पिता विमोचिताहम् च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विषान्महाग्ने पुरुषात् ददर्शनात् असत्सभाया वनवासकृच्छतः मृधे मृधेनेकमहारथास्त्रतो द्रोण्यस्त्रतश्चाश्च हरेभिरक्षिताः विपदः सन्तु न शश्वत् तत्र तत्र जगद्गुरौ भवतो दर्शनम् यस्यात् अपुनर्भव दर्शनम् जन्मेश्वर्यश्रुतश्रीभिः एधमानमदप्पुमान् नैवार्हत्य विधातुम् वै त्वमकिञ्चन गोचरम् नमो किञ्चन वित्ताय निवृतगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वाम् कालमीशानम् अनादिनिधनम् विभुम् समम् चरन्तम् सर्वत्र भूतानाम् यन्मिथः कलिः न वेद कश्चित् भगवश्चिकीर्षितम् तवेहमानश्च नृणाम् विडम्बनम् न यस्य कश्चित् दयितोऽस्ति कर्हि चेत् द्वेष्यश्च यस्मिन् विषमा मतिर्नृणाम् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यङ् नृषसु यादःसु तदत्यन्तविडम्बनम् गोप्या ददे त्वहि कृतागसदाम तावत् याते दशाश्रुकलिलाञ्जन सम्भ्रमाक्षम् वक्त्रम् निनीय भयभावनया स्थितस्य सा माम् विमोहयति भीरपि यद्बिभेते केचिदाहुरजम् जातम् पुण्यश्लोकस्य कीर्तये यदो प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्याम् याचितोऽभ्यगात् अजस्त्वमस क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान्ये भुवो नाव इवो दधौ सेदन्त्या भूरि भारेण जातो ह्यात्मभुवार्थितः भवेस्मिन् क्लिश्यमानानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभीष्णशः स्मरन्ति नन्दन्ति तवेहितम् जनाः त एव पश्यन्त्यचिरेण तावकम् भव प्रबाहो परमम् पदाम्बुजम् अप्यद्यनस्त्वम् सुकृते हित प्रभो जिहाससे स्वित्सुहृदोऽनुजे विनः येषाम् न चान्यद्भवता पदाम्बुजात् परायणम् राजसयोजितम् हसाम् केवयम् नाम रूपाभ्याम् यदुभिः पाण्डवाः भवतो दर्शनम् यर्हि ऋषिकाणाम् विवेशितुः नेयम् शोभ्यस्यते तत्र यदेन्दानिम् गदाधर त्वत्पदैरङ्किता भाते स्वलक्षणविलक्षितैः इमे जनपदा स्विद्धा सुपक्वोषधिविरुधः वनाद्रिन्नद्युदन्वन्तो
ये दन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमम् छिन्दे दृढम् पाण्डुषु वृष्णिषु त्वयि मेऽन्य विषया मतिर्मधुपते सकृत् रतिमुद्वहता दग्धा गङ्गे भोगमुदन्वते श्रीकृष्ण कृष्ण सख वृष्ण ऋषभावनिधृग् राजन्यवंशदहना नपवर्ग वेद्य गोविन्द गोद्विज सुरार्तिहरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। सूत उवाच पृथयेत्थम् कलपदे परिणूताखिलोदयः मन्दम् जहास वैकुण्ठो मोहयन्निव मायया ताम् बाढमित्युपामन्त्र्य प्रविश्य गजसा वयम् स्त्रियश्च स्वपुरम् यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाद्यैरेश्वरे हाग्ये कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपीतिहासे नाबुध्यत शुचार्पितः आह राजा धर्मसुत चिन्तयन् सुहृदाम् वदम् प्रकृतेनात्मना विप्राः स्नेहमोहवशम् गतः अहो मे पश्यता ज्ञानम् हृदि रूढम् दुरात्मनः पारक्यस्यैव देहस्य बह्वयो मे क्षोणिहिर्हता बालद्विजसुरिन्मित्र पितृभ्रातृगुरुद्रुहः न मे स्यान्निरयान्मोक्षो यपि वर्षायुतायुतैः नैनो राज्ञा प्रजा भरतो धर्मयुद्धे विधोद्विषाम् इति मे न तु बोधाय कल्पते शासनम् वचः स्त्रीणाम् बद्धत बन्धूनाम् द्रोहो योऽसाभिहोत्थितः कर्मभिर्गृहमेधेये नाहम् कल्पो व्यपोहितुम् यथा पङ्केन पङ्काम्ब सुरया वा सुराकृतम् भूतहत्याम् तथैवैकाम् न यज्ञर्माष्टुमर्हते। इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे कुन्तीस्तुतिर्युधिष्ठिरानुतापो नामाष्टमोऽध्यायः।